ரியா ஓகே. இப்போ வந்து நான் பாஸ் साग्रहण्येष्यायजते इमाञ्जमतां सङ्गृह्णामीति द्वादशारत्नेरशना भवति द्वादशमासाः संवत्सरः संवत्सरमेवावरुन्धे औञ्जी भवति ऊर्ध्वैमुञ्जाः ऊर्जमेवावरुन्धे चित्रानक्षत्रं भवति चित्रं वा एतत्कर्म यश्वमेतः समृद्ध्यै पुण्यनामदेवजनमभ्यवस्यति पुण्यामेव तेन कीर्तिमभिदजति पदादीकृतिः समावहन्त्या सुब्रह्मण्यायाः सुवर्गस्य लोकस्य समष्ट्यै एष श्मश्रुवपते नखाने कृन्दते ततोहावते स्नाति अहतं वातः परिदत्ते पादमनोपहत्ति अजयरोगोऽसति स्वर्गस्य लोकस्य गुप्तैः तात्रिञ्जागरयन्त आसते स्वर्गस्य लोकस्य समष्ट्यै तस्यै आपो भवन्ति ततश्वपो वा अश्वः प्राजापत्यः समृद्ध्यै तादिभ्यः समावृता भवन्ति दिक्षु वा आपः अन्नं वा आपः अभ्यो वा अन्नं जायते एकाभ्योऽन्नं जायते तदवरुन्धे तावद्ब्रह्मौसनं पचति वेद एव तद्दधाति चतुश्रावो भवति इक्ष्वेव प्रतिष्ठति भजतो रत्नो भवतः भजत एवास्मिन् ऋतं दधाति उद्धरति शतत्वाय सर्पिष्वान् भवति मेध्यत्वाय चत्वार आरुषेया प्राश्नन्ति ईशानेव ज्योतिषु जहोति चत्वारि हिरण्यानि ददाति ईशाने तज्ज्योतिः विश्ववरुन्धे यदाशमुच्छिष्यते तस्मिन् प्रशनान्यनत्ति प्रजापतिर्वा ओदनः प्रेत आज्यम् यदाज्येर्शनान्यनत्ति प्रजापतिमेव रेतसा समर्थयति धर्मवीरशना भवति भुवा एष कुजरो मेध्यमुपगच्छति यदश्वः पवित्रं ते गर्भाः यद्गर्भमजीर्षणा भवति पुनात्येवैनं पूतमेनं मेध्यमा लभते अश्वस्य वा आलब्धस्य महिमोदक्रामते तन्महत्विजः प्राविशत् तन्महत्विजां महत्विक्तं यन्महत्विजः प्राश्नन्ति महिमानमेवास्मिन् तद्दधति अश्वस्य वा आलब्धस्य रेतमुदक्रामते तत्सुवर्णं हिरण्यमभवत् यत्सुवर्णं हिरण्यं ददाति वेददेव तद्दधाति ओदने ददाति प्रेतो वा ओदनः प्रेतो हिरण्यं प्रेतसैवास्मिन् प्रेतो दधाति यो वै ब्रह्मणे देवेभ्यः प्रजापतये प्रजापतये प्रतिप्रोच्याश्वं मेध्यं बध्नाति आदेवताभ्यो वृष्यते पापीयान् भवति यः प्रतिप्रोच्य देवताभ्य आवृष्यते वसीयान् भवति यदाह ब्रह्मन्नश्वं मेध्यं हन् स्यान् देवेभ्यः प्रजापतये तेन राज्यासमिति ब्रह्म वै ब्रह्मा ब्रह्मण एव देवेभ्यः प्रजापतये प्रतिप्रोच्याश्वं मेध्यं बध्नाति तदेवताभ्य आवृष्यते वसीयान् भवति देवस्य कालव्यः प्रसवतिर्षणादत्ते प्रसोत्यै अश्विनोर्बाहुभ्यामित्याह अश्विनो हि देवानामध्वर्यो आस्ताम् ओष्मास्ताभ्यामित्याहृत्यैर्यर्थं वा एतद्यज्ञस्य यदयुजुष्टेन क्रियते इमामगर्भण्डशनामृतस्येत्यधिपदयुजुष्टत्यै यज्ञस्य समृद्ध्यै तदाहुः द्वादशारत्नीर्षणा कर्तव्या त्रयोदशारत्नी इति वृषभो वा एष ऋतूनां यत्संवत्सरः तस्य त्रयोदशो मासो वृषभम् वृषभ एष यज्ञानां यदश्वमेधः यथा वा ऋषभस्य वृषभम् एवमेतस्य वृषभम् त्रयोदशवरत्नयं वृषराजामुपादधाति यथा ऋषभस्य वृषभकं सर्गस्करोति तादृगेव तत् पूर्व आयुषु विदतेषु कव्येत्याह आयुरेवास्मिन् दधाति तया देवास्तुतमापभोभरित्याह भूतिमेवोपावर्तते ऋतस्य तामं सरभारपन्तीत्याह सत्यं वा ऋतं सत्येनैवैनमृतेनारभते अभिधा असीत्याह तस्मादश्वमेधयाजी सर्वाणि भूतान्यभिभवति भुवनमसीत्याह भूमानमेवोपैति यन्तासीत्याह यन्तारमेवैनं करोति धर्तासीत्याह धर्तारमेवैनं करोति सोऽग्निं वैश्वानरमित्याह अग्नावेवैनं वैश्वानरे जुहोति सप्रथमित्याह प्रजयैवैनं पशुभिः प्रजयति स्वाहाकृतमित्याह होम एवाश्चीषः पृथिव्यामित्याह
अस्यामेवैनं प्रतिष्ठापयति यन्ताराड्यन्दादयमनाधरतासि धरुण इत्याह रूपमेवास्येतन्महिमानं याचष्टे कृष्यैत्वा क्षेमायत्वा रय्यैत्वा पोषायत्वेत्याह आशिषमेवैतामाशा अस्ते स्वगात्वा देवेभ्यरित्याह देवेभ्य एवैनज्ञः स्वगा करोति स्वाहा आत्मा प्रजापतयित्याह प्राजापत्यो वा अश्वः यस्या एव देवताया लभ्यते तयैवैनं समर्थयति यः पितरनुजायाः पुत्रः स पुरस्ता अन्नयति यो मातरनुजायाः पुत्रः स पश्चान्नयति युष्मञ्चमेवास्मात् पाप्मानं विबृहतः यो अर्वन्तं जिघातं सरितमभ्यमेति वरुणयिश्वानं चतुरक्षं प्रसूति परोमर्तः परश्वेतुशनश्चतुरक्षस्य प्रहन्ति स्वेव वै पाप्मा भ्रातव्यः पाप्मानमेवास्त्यभ्रातव्यकं हन्ति सैद्रकं मुसलं भवति कर्म कर्मैवास्मै साधयति औगुष्यतेजो हन्ति उग्रश्चल्वां वै देवाश्वचन्यदधो श्रुतीवास्तिरजकं हन्ति पाप्मा वा एवमेत्सतीत्याहुः यो अश्वमेधेन यजदयति अश्वस्याधस्पदमुपास्यति वज्री वा अश्वप्राजापत्यः वज्रेणैव पाप्मानं भ्रातव्यमवक्रामति दक्षिणापप्लावयति पाप्मानमेवास्माच्छमलमपप्लावयति ऐषीक उदूहो भवति आयुर्वा ऋषीका आह आयुरेवास्मिन् दधति अमृतं वा ऋषीका आह अमृतमेवास्मिन् दधति वेदशाखोपसम्बद्धा भवति अप्सुजो निर्वा अश्वः अप्सुजो वेदसः स्वादेवैनयो निर्मिमीते पुरस्तात् प्रत्यञ्चमभ्युदोहति पुरस्तादेवास्मिन् प्रतीच्यमृतं दधाति अहञ्चत्पञ्चवृत्तहन्यति ब्रह्मा निजमानस्य हस्तं गृह्णाति ब्रह्मक्षत्रे एव सन्दधाति अभिप्रत्रेन्द्रभूतधज्मन्नित्यध्वर्यविजमानं वाजयत्यभिजित्यै चत्वारऋत्विजः समुक्षन्ति आप्य देवैनं च तदृभ्यो दिग्भ्योऽभिसमीरयन्ति शतेनाराजपुत्रैः सह ध्वर्युः पुरस्तात् प्रत्यङ्गिष्ठन् प्रोक्षति अनेनाश्रेणमेध्येनेष्वा अयगं राजा वृत्रं वध्यादिति राज्यं वा अध्वर्युः क्षत्रगं राजपुत्रः राज्येनैवास्मिन् क्षत्रं दधाति शतेनाशवरब्दैः सह ब्रह्मा दक्षिणोदं तिष्ठन् प्रोक्षति अनेनाश्वेन मेध्येनेष्वा अजगं राजा प्रतिदृश्योऽस्मिति बलं वै ब्रह्मा बलमराजोग्रः बलेनैवास्मिन् बलं ददाति शतेन सूतग्रामणिभिः सह होताः पश्चात् प्रां तिष्ठन् प्रोक्षति अनेनाश्वेन मेध्येनेष्वा अजगं राजास्यैषः बहुवैवः पुष्पाली वक्पजाधिकारीः बहुव्रीहियवारी बहुमाशजलादीः बहुहिरण्यादि बहुहस्तिकादि बहुदासपूर्णादि रजपत्येमुष्टिवर्ति बहुराजस्पोषादि राजास्मिति भूमा वै होताः भूमासूतग्रामण्यः भूम्नैवास्मिन् भूमानं दधाति शतेन क्षत्रसङ्गृहीतभिः सहोद्गाता उत्तरतो दक्षिणादिष्टं प्रोक्षति अनेनाश्वेन मेध्येनेष्वा अजगं राजा सर्वमायुरेत्विति आयुर्वा उद्गाता आयुः क्षत्रसङ्गृहीतारः आयुषैवात् अन्नायुर्ददाति शतकं शतं भवन्ति शतायुः पुरुषः शतेन्द्रियः आयुष्येवेन्द्रिये प्रतिष्ठति चतुश्शता भवन्ति चतस्रोदिशः दिक्ष्वेव प्रतिष्ठति यथा वै हविषो गृहीतस्य स्कन्दति एवं वा एतदश्वस्य स्कन्दति यन्निक्तमनालब्धमुत्सृजन्ति यत् स्तोक्या अन्वाः सर्वहुतमेवैनं करोत्यस्कन्दाय अस्कन्नकं हिदत् यद्धुतस्य स्कन्दति सहस्रमन्वाः सहस्रसंवितस्तु वर्गो लोकः वर्गश्च लोकश्चाभिजित्यै यत्परिमिता अनुब्रूजात् परिमितमवरुन्धीत अपरिमिता अन्वाः अपरिमितस्तु वर्गो लोकः सुवर्गस्य लोकस्य समष्ट्यै स्तोक्याजुहोति या एव वर्ष्या आपः ता अवरुन्धे तस्याञ्जुहोति इयं वा अग्निर्वैश्वानरः अस्यामेवैना प्रतिष्ठापयति उवाचः प्रजापतिः स्तोक्यासुवा अहमश्वमेधकं सद्यस्थापयामि तेन तदस्तद्यस्तिरेण ददामीति अग्नये स्वाहेत्याह अग्नय एवैनं जुहोति सोमाय स्वाहेत्याह सोमायैवैनं जुहोति सवित्रे स्वाहेत्याह सवित्र एवैनं जुहोति सरस्वती स्वाहेत्याह
सरस्वत्या एवैनं जुहोति पूष्णे स्वाहेत्याह पूष्ण एवैनं जुहोति बृहस्पतये स्वाहेत्याह बृहस्पतय एवैनं जुहोति अपां मोदाय स्वाहेत्याह अद्य एवैनं जुहोति वायवे स्वाहेत्याह वायव एवैनं जुहोति मित्राय स्वाहेत्याह मित्रायैवैनं जुहोति वरुणाय स्वाहेत्याह वरुणायैवैनं जुहोति दशताब्ज एवैनं देवताभ्यो जुहोति दश सम्पादं जुहोति दशाक्षरा विराट् अन्नं विराट् विराजैवान्नाद्यमवरुन्धे प्रभा एषोऽस्माल्लोकाक्षरते यः पराचीराहुतिर्जुहोति पुनः पुनरभ्यावर्तं जुहोति अस्मिन्नेव लोके प्रतिष्ठति एताकं हवासो अश्वेतस्य तद्गच्छिवाचा स्कन्दाय अस्कन्नगुं हिदत् यद्यज्ञस्य तद्गस्थितस्य स्कन्दति प्रजापतये त्वाजुष्टं प्रोक्षामीति पुरस्तात् प्रत्यङ्गष्टं प्रोक्षति अनेनाश्वेन मेध्येन प्रजापतिर्वै देवानां नादो वीर्यावान् अन्नाद्यमेवास्मिन् वीर्यं दधाति तस्मादश्वः पशूनामन्नादो वीर्यावत्तमः इन्द्राग्निभ्यां चेति दक्षिणतः इन्द्राग्नि वै देवानामोजस्थौ बलिष्ठौ ओज एवास्मिन् बलं दधाति तस्मादश्वः पशूनामोजस्थौ बलिष्ठः वायवेत्येति पश्चात् वायुर्वै देवानामाशुस्सारसारितमः जपमेवास्मिन् दधाति तस्मादश्वः पशूनामाशुस्सारसारितमः विश्वेभ्यस्त्वा देवेभ्यः विश्वे वै देवा देवानायशस्कृतमाः यश एवास्मिन् दधाति तस्मादश्वः पशूनायशस्कृतमः देवेभ्यस्तेभ्यधस्तात् देवा वै देवानामपचिततमाः अपचितमेवास्मिन् दधाति तस्मादश्वः पशूनामपचिततमः सर्वेभ्यस्त्वा देवेभ्यरित्युपरिष्टात् सर्वे वै देवाः कृषिवन्तो हरस्विनः कृषिमेवास्मिन् हरो दधाति तस्मादश्वः पशूनां कृषिमान् हरस्वितमः सुरे त्वान्तरिक्षाय त्वा पृथिव्यै त्वेत्याह येभ्य एवैनो लोकेभ्यः प्रोक्षति तते त्वा सुते त्वा त्यस्तोषधेभ्यस्त्वा विश्वेभ्यस्त्वा भूतेभ्यगित्याह तस्मादश्वमेधयाजिनकुं सर्वाणि भूतान्युपजीवन्ति ब्रह्मवादिनो वदन्ति यत्राजावत्योश्वः अथ कस्मादेन मन्याभ्यो देवताभ्यो विप्रोक्षतीः अश्वे वै सर्वा देवता अन्वायत्ताः तञ्यद्विश्वेभ्यस्त्वा भूतेभ्य इति प्रोक्षति देवता एवास्मिन् अन्वायातयति तस्मादश्वे सर्वा देवता अन्वायत्ताः यथा वै हविषो गृहीतस्य स्कन्दति एवं वा एतदश्वस्य स्कन्दति यत्प्रोक्ष्यमनालब्धमुत्सृजन्ति यदश्वचरितानि जुहोति सर्वहुतमेवैनं करोत्यस्कन्दाय अस्कन्नगं हिदत् यद्धुतस्य स्कन्दति ह्रीङ्काराय स्वाहेङ्कृताय स्वाहेत्याह एतानि वा अश्वचरितानि चरितैरेवैनकुं समर्थयति तदाहुः अनाहुतयो वा अश्वचरितानि नैताहोतव्या इति अथो कल्पाहुः होतव्या एव अत्र वा वैवं विद्वानश्वमेधकं सद्गृस्थापयति यदश्वचरितानि जुहोति तस्माद्धोतव्या इति वैर्धावारेणमेतदायतनार्थधाति भ्रातर्यमस्मै जनयति यस्यानायतनेन्यत्राग्नेराहुतिर्जुहोति सावित्र्या इष्याः पुरस्तात् सृष्टकृतः आहवनीयेष्वचरितानि जुहोति आयतनमेवास्याहुतिर्जुहोति नास्मै भ्रातर्यं जनयति तदाहुः यज्ञमुखे होतव्या आह यज्ञस्य कृत्यैः सुवर्गस्य लोकस्यानुख्यात्या इति अथो खल्वाहुः यज्ञमुखे जुहुजात् पशुभिर्यजमानं यद्धयेत् तमसुवर्गाल्लोकात् पद्येत पापीयान् स्यादिति सकृते होतव्या आह यजमानं पशुभिर्यद्धयति अभिसुवर्गं लोकं जयति न पापीयान् भवति अष्टाचत्वारिंशदमश्वरूपाणि जुहोति अष्टाचत्वारिंशदक्षरा जगति जागदोऽश्वः प्राजापत्यः समृद्धैः जुहोति तस्मादेकः प्रजास्पर्धकः विभोर्मात्रा प्रभोः पित्रेत्याह इयं वै माता असौ पिता आभ्यामेवैनं परिददाति अश्वसिंहयोऽसीत्याह शास्त्येवैनमेतत् तस्माच्छिष्टाः प्रजा जायन्ते अत्योऽसीत्याह तस्मादश्वः सर्वान् पशूनत्येति तस्मादश्वः सर्वेषां पशूनां श्रैक्यं गच्छति
प्रयशश्रैष्ठ्यमाप्नोति एवं वेद नरोश्चर्वाचिदप्रतिभाष्यसीत्याह रूपमेवास्वेतन्महिमानं जातस्ते युर्नामासीत्याह एतद्वा अश्वस्य प्रियन्नामधेयम् प्रियेणैवैनं नामधेयेनाभिवदति तस्मादप्याविष्टो सङ्गत्य नाम्ना चेद्भजेते मित्रमेव भवतः आदित्यानां पत्वान् विहीत्याह आदित्यानेवैनं गमयति अन्तरे स्वाहा स्वाहेन्द्राग्यभ्यां विपूर्वहोमान् जुहोति पूर्वदेवद्भुषन्तं भार्यमतिक्रामति भूरसि भुवे त्वा भव्यायत्वा भविष्यते प्रेत्युत्सृजविधर्मत्वाय देव आशापाला एकं देवेभ्यो सम्मेधाय प्रोक्तितं गोपायतेत्याह शतं वै दुर्या राजपुत्रा देवा आशापालाः तेभ्य एवैनं परिददाति ईश्वरो वा अश्वप्रमुक्तः परां परावदङ्गन्धोः यः धृतिस्वाहेह विधृतिस्वाहेहरन्धिस्वाहेह नमधिस्वाहेति चतुर्षपत्सुजुहोति एतावा अश्वस्य बन्धनं ताभिदेवैनं बध्नाति तस्मादश्वप्रमुक्तो बन्धनमागच्छति तस्मादश्वप्रमुक्तो बन्धनं न जहाति राष्ट्रं वा अश्वमेधः राष्ट्रे खलु वा एते व्यायच्छन्ते ये श्वमेधि तेषां यवृतं गच्छन्ति राष्ट्रादेवते राष्ट्रं गच्छन्ति अथय उदृतं न गच्छन्ति राष्ट्रादेवते व्यविच्छिद्यन्ते रावा एष शिच्यते यो बलोऽश्वमेधेन जितते यदमित्रा अश्वं विन्देरन् अन्येतास्तेभ्यः चतुश्शता रक्षन्ति यज्ञस्याघाताय अथान्यमानीय प्रोक्षेयः दैव तदस्तायुश्चित्तिः प्रजापतिरकामयिताश्वमेधेन यजेति ततोऽब्जरास्यते बाणस्य सप्तात्मनो देवता उदब्राह्मन् सा दीक्षा भवत् एतानि वैश्वदेवान्यपश्यत् आन्यजहोत् तैर्वै स दीक्षामवारुन्ध यद्वैश्वदेवानि जहोति दीक्षामेव तैर्यजमानोपरुन्धे सप्तजुहोति सप्तहिता देवता उदक्रामन् अन्वहं जुहोति अन्वहमेव दीक्षामवरुन्धे त्रीणि वैश्वदेवानि जहोति चत्वार्योग्रहणानि सप्त सम्पद्यन्ते सप्तवैशीर्षण्याः प्राणाः प्राणादीक्षा प्राणैरेव प्राणान् दीक्षामवरुन्धे एकविंशतिं वैश्वदेवानि जहोति एकविंशतिर्वैदेव लोकाः पञ्चत्तमः पठिमे लोकाः असावादित्य एकविंशः एषु वर्गो लोकः तद्दैत्यं क्षत्रं सा श्रीः तद्वृद्धस्य विष्टपं तत्स्वाराज्यमुच्यते त्रिपुंशतमौग्रहणानि जुहोति त्रिपुंशदक्षरा विराट् अन्नं विराट् विराजीवान्नाद्यमवरुन्धे त्रेधा विभज्य देवतान् जुहोति त्र्यावतो वै देवाः त्र्यावत इमे लोकाः येषां लोकानामाप्त्यैः येषां लोकानां कृत्यैः अपवा एतस्मात् प्राणाक्रामन्ति यो दीक्षामतिरेक्षयति सप्ताहं प्रचलन्ति सप्तवैशीर्षण्याः प्राणाः प्राणादीक्षा प्राणैरेव प्राणान् दीक्षामवरुन्धे पूर्णाहुतिमुत्तमान् जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति प्रजापतिरश्वमेधमसृजत तकं दृष्टं न किञ्चनोदयच्छत् तं वै ईश्वदेवान्येवोदयच्छन् यद्वै ईश्वदेवान् जुहोति यज्ञस्योद्यत्यै स्वाहाधिमाधीताय स्वाहा स्वाहाधीतं मनसे स्वाहा स्वाहा मनः प्रजापतये स्वाहा ताय स्वाहा कस्मै स्वाहा कदपस्मै स्वाहेति प्राजापत्ये भवतः प्रजापतिमुखाभिरेवैनं देवताभिरुद्यच्छते अदित्यै स्वाहादित्यै भक्त्यै स्वाहादित्यै नवरणीकालै स्वाहेत्याः यम्बा अदितिः अस्या एवैनं प्रतिष्ठायोद्यच्छते सरस्वत्यै स्वाहा सरस्वत्यै बृहत्यै स्वाहा सरस्वत्यै पावकायै स्वाहेत्याः वाग्वै सरस्वती वाचैवैनमुद्यच्छते पूष्णे स्वाहा पूष्णे प्रदत्स्याय स्वाहा पूष्णे नरन्धिकाय स्वाहेत्याः पृषभो वै पूषा पशुभिरेवैनमुद्यच्छते पृष्ठे स्वाहा पृष्ठे दुरीपाय स्वाहा पृष्ठे मधुरूपाय स्वाहेत्याः पृष्ठा वै पशूनां मिथुनानां रूपकृते रूपमेव पशुषु दधाति अथो रूपैरेवैनमुद्यच्छते
विष्णवे स्वाहा विष्णवेन सूर्यपाय स्वाहा विष्णवेन भूजपाय स्वाहेत्याह यज्ञो वै विष्णुः यज्ञादेवैनमुच्यते पूर्णाहुतिमत्तमाञ्जुहोति प्रत्युत्तरधीशयत्वाय सावित्रभट्टाकपालं भ्रातर्निर्वपति अष्टाक्षरा गायत्री गायत्रं प्रातःस्नानं देवेन गायत्र्या छन्दसोऽधिनिर्विमीते अथो प्रातःस्नानेन तेनाप्नोति गायत्रीं छन्दः पवित्रे प्रसवित्र एकादशकपालं मध्यञ्जने एकादशाक्षरात् त्रिष्टुभमाभ्यञ्जनकं सवनम् माभ्यञ्जनादेवैनकं सवनात् त्रिष्टुभश्चन्दसोऽधिनिर्विमीते अथो माभ्यञ्जनमेव सवनं तेनाप्नोति त्रिष्टुभञ्छन्दः सवित्रा सवित्रे द्वादशकपालमपराह्ने द्वादशाक्षरा जगति जागतं तृतीयसवनं तृतीयसवनादेवैनं जगत्याश्चन्दसोऽधिनिर्विमीते अथो तृतीयसवनमेव तेनाप्नोति जगतीं छन्दः ईश्वरो वा अश्वः प्रमुक्तः पराम्परापदं गन्धोः यः धृतिस्पाहेह विधृतिस्पाहेह रन्धिस्पाहेह रमधिस्पाहेधिजतस्र आहुतिर्जुहोति चतस्रो दिशः दिग्भिरेवैनं परिगृह्णाति आश्वत्थो व्रजो भवति प्रजापतिर्देवेभ्यो निलायत अश्वो रूपं कृत्वा सोऽश्वत्थेदं वत्सरमतिष्ठते तदश्वत्थस्य अश्वत्थत्वं यदाश्वत्थो व्रजो भवति स एवैनय्यो नो प्रतिष्ठापयति ब्रह्मन् ब्राह्मणो ब्रह्मवर्चसी जायतामित्याह ब्राह्मण एव ब्रह्मवर्चसं ददाति तस्मात् पुरा ब्राह्मणो ब्रह्मवर्चस्य जायत आस्मिन् राष्ट्रे राजन्यैषं शूरो महारथो जायतामित्याह राजन्य एव शौर्यं महिमानं ददाति तस्मात् पुरा राजन्यैषं शूरो महारथो जायत भोग्धेन नित्याह हेन्वामेव वजो ददाति तस्मात् पुरादो बुद्धिधेन प्रजायत मोढानद्वानित्याह अनडप्येव वीर्यं दधाति तस्मात् पुरा मोढानद्वान जायत आशुस्तप्तिरित्याह अक्ष एव जवं दधाति तस्मात् पुराशुरष्टो जायत योषेत्याह योषित्येव रूपं दधाति तस्मात् स्त्रीयुवतिः प्रिया भावुका जिष्णोरथेष्टावित्याह आहवै तत्र जिष्णोरथेष्टा जायते यत्रैतेन यज्ञेन यजन्ते सभे योजुवेत्याह यो वै पूर्ववयसि सभे योजुवाः तस्माद् विवापमान् यो भावुकः आस्ते यजमानस्य वीरो जायतामित्याह आहवै तत्र यजमानस्य वीरो जायते यत्रैतेन यज्ञेन यजन्ते कामेन कामेन पर्जन्यो वर्षद्विद्याः कामेन कामे हवै तत्र पर्जन्यो वर्षति यत्रैतेन यज्ञेन यजन्ते फलिन्यो नमोषधयः पच्यन्तामित्याह फलिन्यो हवै नमोषधयः पच्यन्ते यत्रैतेन यज्ञेन यजन्ते योगक्षेमो न कल्पतामित्याह कल्पते हवै तत्र प्रजाभ्यो योगक्षेमः यत्रैतेन यज्ञेन यजन्ते प्रजापतिर्देवेभ्यो यज्ञान् व्यादिशत् स आत्मन्नश्वमेधमदत्त तं देवा अब्रुवन् एष वा यज्ञः यदश्वमेधः अप्येव नोऽत्राश्वति तेभ्य एतानन्न होमान् प्रायच्छत् तान् जुहोत् तैर्वैष देवानः प्रीणात् यदन्न होमान् जुहोति देवानेव तैर्यजमानः प्रीणाति आज्यैर्जुहोति अग्ने वा एतद्रूपम् यदाज्येन जुहोति अग्निमेव प्रीणाति मधुना जुहोति महत्यैवा एतद्देवतायै रूपम् यन्मधुना जुहोति महतीमेव तद्देवतां प्रीणाति तण्डुलैर्जुहोति वसूनां वा एतद्रूपम् यत्तण्डुलैर्जुहोति वसूनेव तत्प्रीणाति पृथुकैर्जुहोति रुद्राणां वा एतद्रूपम् यत्पृथुकैर्जुहोति रुद्रानेव तत्प्रीणाति लाजैर्जुहोति आदित्यानां वा एतद्रूपं यल्लाजाः यल्लाजैर्जुहोति आदित्यानेव तत्प्रीणाति करम्बैर्जुहोति विश्वेषां वा एतद्देवानां रूपं यत्करम्बाः यत्करम्बैर्जुहोति विश्वानेव तद्देवान् प्रीणाति धानाभिर्जुहोति नक्षत्राणां वा एतद्रूपं यद्धानाः यद्धानाभिर्जुहोति नक्षत्राण्येव प्रीणाति शक्तिभिर्जुहोति प्रजापतिर्वा एतद्रूपं यत्शक्तवः यत्शक्तिभिर्जुहोति प्रजापतिमेव तत्प्रीणाति वसूस्यैर्जुहोति
सर्वासात्मा एतद्देवतानां रूपं यन्मसूर्याणि यन्मसूस्यैर्जुहोति सर्वा एव देवताः तद्देवताः प्रीणाति प्रियङ्कदण्डलैर्जुहोति प्रियाङ्गा हवैनामैते एतैर्वै देवा अश्वस्याङ्गानि समदधुः यत्प्रियङ्कदण्डलैर्जुहोति अश्वस्यैवाङ्गानि सुन्दधाति दशाङ्गानि जुहोति दशाक्षरादिराट्कृत्स्यान्नाद्यस्यावरुद्धै प्रजापतिरश्वमेघमसृजतां तकुं दृष्टकुं रक्षादस्तिविभागं सन् स एतान् प्रजापतिर्नक्तकुं होमान् पश्यत् तान् जुहोरे तैर्वैतयज्ञाद्रक्षागस्य वाहन् यन्नक्तकुं होमान् जुहोति यज्ञादेवतैर्यजमानो रक्षागस्य वहन्ति आज्येन जुहोति वज्रो वा आज्यं वज्रेणैव यज्ञात् रक्षागस्य वहन्ति आज्यस्य प्रतिपदं करोति प्राणो वा आज्यं मुखत एवाद्य प्राणं ददाति अन्नहोमान् जुहोति शरीरवदेवावरुन्धे यत्यासं जुहोति उभयस्यावरुद्धै नक्तं जुहोति रक्षसामवहन्ति आज्येनान्ततो जुहोति प्राणो आज्यं भजत एवास्य प्राणं दधाति पुरस्ताच्च वरिष्ठाच्च एकस्मै स्वाहे